ఉన్న బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకే మేము కొంటాం. శర్మ గోల్డ్ కంపెనీ. అత ధ్యానం ప్రవక్ష్యామి శృణు సర్వాంగ సుందరీ యత్కృతం దేవదేవేన ధ్యానం హనుమతః ప్రియం పంచవక్త్రం మహాభీమం త్రిపంచనయనైర్యుతం బాహుభిర్దశభిర్యుక్తం సర్వకామార్థసిద్ధిదం పూర్వం తు వానరం వక్త్రం కోటిసూర్యసమప్రభం దంష్ట్రాకరాళవదనం భ్రుకుటీకుటిలేక్షణం అస్యైవ దక్షిణం వక్త్రం నారసింహం మహాద్భుతం అత్యుగ్రతేజవపుషం భీషణం భయనాశనం పశ్చిమం గారుడం వక్త్రం వక్త్రతుండం మహాబలం సర్వనాగాప్రశమనం విషభూతాదికృంతనం ఉత్తరం సౌకరం వక్త్రం కృష్ణం దీప్తం నభోపమం పాతాళసింహవేతాళ జ్వరరోగాదికృంతనం ఊర్ధ్వం హయాననం ఘోరం దానవాంతఃకరం పరం ఏన వక్త్రేణ విప్రేంద్ర తారకఖ్యం మహాసురం జగాన సరసం తత్స్యాత్ సర్వశాస్త్రహరం పరం ధ్యాత్వా పంచముఖం రుద్రం హనుమంతం దయానిధిం ఖడ్గం త్రిశూలం ఖట్వాంగం పాశాంకుశపర్వతం ముష్టిం కౌమదకీం వృక్షం ధారయంతం కమండలం బిందిపాలం జ్ఞానముద్రాం దశాభిమునిపుంగవం ఏతాని యుధజాలాని ధారయంతం భజామ్యహం ప్రీతాసనోపవిష్టం తం సర్వాభరణభూషితం దివ్యమాల్యాంబరధరం దివ్యగంధానులేపనం సర్వాశ్చర్యమయం దేవం హనుమద్విశ్వతోముఖం పంచాస్యం అచ్యుతం అనేక విచిత్రవర్ణావక్త్రం శశాంకశిఖరం కపిరాజవర్యం పీతాంబరాదిముఖతైరూపశోభితాంగం పింగాక్షం ఆద్యం అనిశం మనసా స్మరామి మర్కటీశం మహోత్సాహం సర్వాశ్రుహరం పరం శత్రుసంహారమాం రక్ష శ్రీమన్నాపడనుద్ధర ఓం హరిమరకటమరకటమంత్రమిదం పరిలిఖ్యతి లిఖ్యతి వామతలి యది నశ్యతి నశ్యతి శత్రుకలాం యది ముంచతి ముంచతి వామలతా ఇదం కవచం పఠిత్వాత్ మహాకవచ పఠే నరః ఏకవారం జపే స్తోత్రం సర్వశత్రునివారణం ద్వివారం తు పఠే నిత్యం పుత్రపౌత్రప్రవర్ధనం త్రివారం చ పఠే నిత్యం సర్వసమప్తకరం శుభం చతుర్వారం పఠే నిత్యం సర్వరోగనివారణం పంచవారం పఠే నిత్యం సర్వలోకవశంకరం షడ్వారం చ పఠే నిత్యం సర్వదేవావశంకరం సప్తవారం పఠే నిత్యం సర్వసౌభాగ్యదాయకం
अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेर्ध्रुवम् कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजवपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशाङ्कुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम् एतानि युधजालानि धारयन्तं भजाम्यहम् प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यम् अच्युतम् अनेक विचित्रवर्णावक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गं पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाश्रुहरं परं शत्रुसंहार मां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः
एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसमाप्तकरं शुभम् चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षड्वारं च पठे नित्यं सर्वदेवावशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेर्ध्रुवम् कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजवपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशाङ्कुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम् एतानि युधजालानि धारयन्तं भजाम्यहम् प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यम् अच्युतम् अनेक विचित्रवर्णावक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गम्
पिङ्गाक्षम् आद्यम् अनिशम् मनसा स्मरामि। मर्कतीशं महोत्साहं सर्वाश्रुहरं परं शत्रुसंहार मां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठे नित्यं सर्वसमाप्तकरं शुभम् चतुर्वारं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करं षड्वारं च पठे नित्यं सर्वदेवावशङ्करं सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदं नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनं रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेर्ध्रुवम् कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्। अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दरी यत्कृतं देवदेवेन ध्यानं हनुमतः प्रियं पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतं बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम् पूर्वं तु वानरं वक्त्रं कोटिसूर्यसमप्रभं दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजवपुषं भीषणं भयनाशनम् पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलं सर्वनागाप्रशमनं विषभूतादिकृन्तनम् उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमं पातालसिंहवेताल ज्वररोगादिकृन्तनम् ऊर्ध्वं हयाननं घोरं दानवान्तकरं परं येन वक्त्रेण विप्रेन्द्र तारकख्यं महासुरं जगानसरसं तत्स्यात् सर्वशास्त्रहरं परं ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशाङ्कुशपर्वतं मुष्टिं कौमदकीं वृक्षं धारयन्तं कमण्डलं बिन्दिपालं ज्ञानमुद्रां दशाभिमुनिपुङ्गवम् एतानि युधज
भजाम्यहम्। प्रीतासनोपविष्टं तं सर्वाभरणभूषितं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखं पञ्चास्यम् अच्युतम् अनेक विचित्रवर्णावक्त्रं शशाङ्कशिखरं कपिराजवर्यं पीताम्बरादिमुखतैरूपशोभिताङ्गम् पिङ्गाक्षम् आद्यम् अनिशं मनसा स्मरामि। मर्कटीशं महोत्साहं सर्वाश्रुहरं परं शत्रुसंहारमां रक्ष श्रीमन्नापडनुद्धर। ॐ हरिमरकटमरकटमन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकलां यदि मुञ्चति मुञ्चति वामलता। इदं कवचं पठित्वात् महाकवच पठे नरः एकवारं जपे स्तोत्रं सर्वशत्रुनिवारणम् द्विवारं तु पठे नित्यं पुत्रपौत्राप्रवर्धनम् त्रिवारं च पठे नित्यं सर्वसमाप्तकरं शुभम् चतुर्वारं पठे नित्यं सर्वरोगनिवारणम् पञ्चवारं पठे नित्यं सर्वलोकवशङ्करम् षड्वारं च पठे नित्यं सर्वदेवावशङ्करम् सप्तवारं पठे नित्यं सर्वसौभाग्यदायकम् अष्टवारं पठे नित्यं मिष्टकामार्थसिद्धिदम् नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेर्ध्रुवम् कवचस्मतरणेनैव महाबलमवाप्नुयात् सुदर्शनसंहितायां श्रीरामचन्द्रसीताप्रोक्तं श्रीपञ्चमुखहनुमत्कवचं सम्पूर्णम्।